कक्षा 6वीं की छात्रा हूँ। मेरे विद्यालय का नाम मूना मॉडर्न इंग्लिश मीडियम स्कूल सारंगढ़ है और आज का मेरा विषय है वाटिका। इयम् एका वाटिका अस्ति, अत्र सुरभितानि पुष्पाणि सन्ति, सुन्दराः खगाः च कुञ्जन्ति। इयम् शोभना वाटिका अस्ति, तत्र एकः सरोवरः अस्ति, तत्र एकः श्वेतं कमलं विकसति। चञ्चलाः मीनाः सरोवरे तरन्ति, अत्र अनेकाः बालकाः क्रीडन्ति। वाटिकायाम् अनेकाः वृक्षाः सन्ति। मम विद्यालये समीपे एका वाटिका अस्ति। धन्यवादः। सुप्रभातम्। मम नाम आदित्य साधना अस्ति। अहं षष्ठी कक्षायां पठामि। मम विद्यालयस्य नाम मूना मॉडल अंग्रेजी माध्यम विद्यालय सारंगढ़ अस्ति। मम विषय वाटिका अस्ति। यम एका वाटिका अस्ति, अत्र सुरभितानि पुष्पाणि सन्ति, सुन्दराः खगाः च कुञ्जन्ति। यम शोभना वाटिका अस्ति, तत्र एकः सरोवरः अस्ति, तत्र एकं श्वेतं कमलं विकसति। चञ्चलाः मीनाः सरोवरे तरन्ति, वाटिकायाम् अनेकाः वृक्षाः सन्ति, अत्र अनेकाः बालकाः क्रीडन्ति। मम विद्यालयस्य समीपे एका वाटिका अस्ति। धन्यवादः। सुप्रभातम्। मम नाम ज्योतिमैलाङ्गे अस्ति। अहं षष्ठी कक्षायां पठामि। मम विद्यालयस्य नाम मूना मॉडर्न अंग्रेजी माध्यम विद्यालय सारंगढ़ अस्ति। अस्य मम विषयः वाटिका। यम एका वाटिका अस्ति, अत्र सुरभितानि पुष्पाणि सन्ति, सुन्दराः खगाः च कुञ्जन्ति। यम शोभना वाटिका अस्ति, तत्र एकः सरोवरः अस्ति, तत्र एकं श्वेतं कमलं विकसति। चञ्चलाः मीनाः सरोवरे तरन्ति, अत्र अनेकाः बालकाः क्रीडन्ति। वाटिकायाम् अनेकाः वृक्षाः सन्ति। मम विद्यालय समीपे एका वाटिका अस्ति। धन्यवादः। सुप्रभातम्। मम नाम आर्य भवानी अस्ति। मम षष्ठी कक्षायां पठामि। वाटिका अस्ति, तत्र एकः सरोवरः अस्ति, तत्र एकः श्वेतं कमलं विकसति। चञ्चलाः मीनाः सरोवरः तरन्ति, अत्र अनेकाः बालकाः क्रीडन्ति। वाटिकायाम् अनेकाः वृक्षाः सन्ति। मम विद्यालये समीपे एक वाटिका अस्ति। धन्यवादः। सुप्रभातम्। मेरा नाम मानसी बंजारे है। मैं कक्षा 6वीं की छात्रा हूँ। मेरे विद्यालय का नाम मूना मॉडर्न अंग्रेजी माध्यम विद्यालय सारंगढ़ है। मेरे विषय का नाम वाटिका है। इयम् एका वाटिका अस्ति, अत्र सुरभितानि पुष्पाणि सन्ति, सुन्दराः खगाः च कुञ्जन्ति। इयम् शोभना वाटिका अस्ति, तत्र एकः सरोवरः अस्ति, तत्र एका श्वेतं कमलं विकसति। चञ्चलाः मीनाः सरोवरः तरन्ति, अत्र अनेकाः बालकाः क्रीडन्ति। वाटिकायाम् अनेकाः वृक्षाः सन्ति। मम विद्यालयस्य समीपे एका वाटिका अस्ति। धन्यवादः।